माशु च सम्पदं दैवीम् अभिजातोऽसि पाण्डव। द्वौ भूतसर्गौ लोकेऽस्मिन् दैव आसुर एव च। दैवो विस्तरशः प्रोक्तः आसुरं पार्थ मे शृणु। ॐ नमो ॐ प्रवृत्तिं च निवृत्तिं च जनान विदुरासुराः। न शौचं नापि चाचारो न सत्यं तेषु विद्यते। ॐ नमो भगवते ॐ असत्यमप्रतिष्ठन्ते जगदाहुरनीश्वरम् अपरस्परसम्भूतं किमन्यत् कामहैतुकम्। ॐ नमो भगवते ॐ एतां दृष्टिमवष्टभ्य नष्टात्मानोपबुद्धयः प्रभवन्त्युग्रकर्माणः क्षयाय जगतो हिताः। ॐ नमो भगवते ॐ चिन्ताम् अपरिमेयाञ्च प्रलयान्तामुपाश्रिताः कामोपभोगहरमा एतावदिति निश्चिताः। ॐ नमो भगवते ॐ आशापाशशतैर्बद्धाः कामक्रोधपरायणाः ईहन्ते कामभोगार्थम् अन्यायेनार्थसञ्चयान्। ॐ नमो भगवते ॐ इदमद्य मया लब्धम् इमं प्राप्स्ये मनोरथम् इदमस्तीदमपि मे भविष्यति पुनर्धनम्। ॐ नमो भगवते ॐ असौ मया हतः शत्रुः हनिष्ये च परानपि ईश्वरोऽहमहं भोगी सिद्धोऽहं बलवान् सुखी। ॐ नमो ॐ आढ्योऽभिजनवानस्मि कोऽन्योऽस्ति सदृशो मया यक्षे दास्यामि मोदिष्य इत्यज्ञानविमोहिताः। ॐ नमो भगवते ॐ अनेकचित्तयते त्यागे सत्त्वसमाविष्टो मेधावी छिन्नसंशयः। ॐ नमो ॐ न हि देहभृता शक्यं त्यक्तुं कर्माण्यशेषतः यस्तु कर्मफलत्यागी